नमस्कार प्रिय दर्शकों दुर्लभ तंत्र साधना चैनल में आप सभी का स्वागत है प्रिय दर्शकों आज हम आपके लिए भगवान देव का बहुत ही प्रभावशाली महामंत्र लेकर आए हैं ज्योतिष शास्त्र में सनी देव को क्रूर ग्रह के रूप में जाना जाता है वहीं सनी देव को न्याय प्रधान भी कहा जाता है क्योंकि सनी देव भक्तों को उनके कर्म के अनुसार शुभ व अशुभ फल देते हैं जीवन में सुख समृद्धि और शांति बनी रहे इसके लिए सनी वार के दिन सनी देव की पूजा जरूर करनी चाहिए कहा जाता है कि जिन भक्तों को सनी देव का आशीर्वाद प्राप्त हो जाता है वह रंग से राजा बन जाता है और उसके जीवन के सारे कष्ट दूर हो जाते हैं इस मंत्र को जप करने की विधि ज़्यादा कठिन नहीं है इसे आप भी कर सकते हैं तो आपको शनिवार के दिन सुबह स्नान करके काले रंग के कपड़े को धारण करना है इसके साथ ही काले रंग से मिलता जुलता रंग जैसे सलेटी रंग हो या बैगनी रंग हो उसे पहनना है सनी देव के मंदिर में जाकर नीले रंग का फूल चढ़ाएं कुश के आसन पर बैठकर इस महामंत्र का जप करना है आपको इस मंत्र का निश्चित ही लाभ प्राप्त होगा आपको असुविधा ना हो इसलिए हमने इस मंत्र को लिखित माध्यम में भी उपलब्ध कराया हुआ है जो कि आपके स्क्रीन पर दिख रहा होगा आप इसे लिख सकते हैं याद कर सकते हैं तो चलिए ज़्यादा विलंब न करते हुए हम इस महामंत्र का एक सौ आठ बार उच्चारण करते हैं नीलांजन समाभाम रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्तण्डसम्भोतं तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैः शरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्तण्डसम्भोतं तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्तण्डसम्भोतं तं नमामि सनः नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि सनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामा म्भोतं तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनः शरं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनः शरं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासम् रविपुत्रं यमाग्रजं।, रवि यमाग्रजं छाया तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया तं नमामि शनः शरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनश्चरम् नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनशरं नीलाञ्ज समाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैः शरं रविपुत्रं यमाग्रजं छाया तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनश्चरं नीलाञ्जनसमाभासम् रविपुत्रं नियमाग्रजं छाया तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मातण्डसम्भोतं तं नमामि सनः शरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मातण्डसम्भोतं तं नमामि सनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजम् छाया मार्तण्डसम्भोतं तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया तं नमामि शनः शरं रविपुत्रं यमाग्रजं छाया तं नमामि शनः शरं नीलाञ्जनसमाभासं रविपुत्रं, यमा रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि सनश्चरं नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छाया तं नमामि शनश्चरम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनैश्चरं नीलाञ्जनसमाभासम् रविपुत्रं यमाग्रजं छाया तं नमामि सनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया तं नमामि शनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि सनशरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्ताण्डसम्भोतं तं नमामि शनः शरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्ताण्डसम्भोतं तं नमामि शनैश्चरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मार्तण्डसम्भोतं तं नमामि सनः शरं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया मार्तण्डसम्भोतं तं नमामि सनः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छाया दण्डसम्भोतं तं, तं नमामि सनशरम्